पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वंदे संस्कृतमातरम्। हरि ओं सुप्रभातम्। आत्मीय संस्कृत छात्राः भवन्तः सर्वे अष्टमी कक्षायां संस्कृतम् अधीत्य अस्मिन् वर्षे नवमी कक्षायाः प्रवेशं कृतवन्तः। भवतां सर्वेषां हार्दं स्वागतम्। अत्र विद्यागमयोजनायां संवेदनाम्ना एषा कक्षा प्रचाल्यते। प्रियछात्राः, संस्कृतभाषायाः परिचयः गतवर्षे भवद्भिः प्राप्तः। नमः पाणिनये इति वदामः। संस्कृतव्याकरणस्य कर्ता पाणिनिमहर्षिः, सः प्रातस्मरणीयः। ಆತ್ಮೀಯ ವಿದ್ಯಾರ್ಥಿಗಳೇ, ನೀವೆಲ್ಲ 8ನೇ ತರಗತಿಯನ್ನು ಮುಗಿಸಿ 9ನೇ ತರಗತಿಗೆ ಪ್ರವೇಶ ಮಾಡಿದ್ದೀರಾ. ಸಂಸ್ಕೃತ ಭಾಷೆಯಲ್ಲಿರುವ ಅಗಾಧತೆ, ಅದರ ಶ್ರೀಮಂತಿಕೆ, ಅದರ ವೈಶಾಲ್ಯ ಸ್ವಲ್ಪ ಮಟ್ಟಿಗೆ 8ನೇ ತರಗತಿಯಲ್ಲಿ ಪರಿಚಯ ಆಗಿದೆ. ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯದ ಅಗಾಧತೆಯನ್ನು ಅರ್ಥೈಸಿಕೊಳ್ಳಲು ವ್ಯಾಕರಣದ ಜ್ಞಾನವೂ ಕೂಡ ಅತ್ಯಂತ ಅನಿವಾರ್ಯ. ಅಸ್ಯಾಂ ಕಕ್ಷ್ಯಾಯಾಂ ಕೃದಂತ ಇತಿ ವಿಚಾರಂ ಪರಿಶೀಲಯಾಮಃ. प्रिय छात्राः, तर्हि कृदन्तः नाम किं? तत्र कति प्रकाराः सन्ति? उदाहरणानि कानि इति प्रश्नः आगच्छति खलु? प्रिय छात्राः, पश्यामः। धातुः इति पदं श्रुतं भवद्भिः. धातुः नाम क्रियापदस्य मूलरूपं. सत्यं खलु लावण्य? बहु समीचीनं। कीर्तना, भवती अपि वक्तुं प्रयत्नं करोतु। धातुः नाम क्रियापदस्य मूलरूपं. कति धातवः सन्ति दर्शन् वदति वा? 2000 धातवः सन्ति. बहु समीचीनं। पश्यन्तु, नियमं पश्यन्तु। कृत् प्रत्ययान्ताः शब्दाः कृदन्ताः. कृत् प्रत्ययाः धातुभ्यः भवन्ति. तर्हि कृत् प्रत्ययाः केभ्यः भवन्ति इति प्रश्नः. कृत् प्रत्ययः धातोः भवति इति विवरणम्. इदानीं पश्यामः। धातुः, कृत् प्रत्ययः, कृदन्तः. विवरणं ज्ञातं. धातुः भवति, तदनन्तरं कृत् प्रत्ययस्य योजनं भवति, अनन्तरं कृदन्तस्य रूपसिद्धिः भवति. अवगतं? समीचीनं। पश्यन्तु उदाहरणं। प्रियछात्राः, अतीव सरलमस्ति संस्कृतव्याकरणं. पठिति धातुः स्वीकृतः, त्वा इति प्रत्ययस्य संयोजनं कृतं, पठित्वा इति रूपसिद्धिः. पश्यतु, पठित्वा इति रूपं सिद्धमस्ति. एवमेव अन्यानि रूपाणि अपि परिशीलनीयानि. गम् गत्वा इति भवति, खाद् खादित्वा इति भवति, एवं श्रु श्रुत्वा इति भवति. प्रियछात्राः, एकम् उदाहरणं सम्यक् अवगत्य अन्यानि उदाहरणानि ज्ञातव्यानि. तर्हि कृदन्ते कति भेदाः सन्ति आचार्य इति प्रश्नः भवति. पश्यन्तु, प्रधानतया कृदन्त अव्ययानि, कृदन्त नामपदानि इति भेदद्वयमस्ति. तस्य विशेषणानि इत्यपि नाम. प्रियछात्राः, अस्मिन् वर्षे वयं नाम नवमी कक्षायां कृदन्त अव्ययस्य ज्ञानं प्राप्नुमः. उदाहरणसहितं परिचयं प्राप्नुमः. कृदन्त नामपदस्य 10मी कक्षायां पाठ्यते. समीचीनं परिचयः भवति. पश्यन्तु, कृदन्त अव्यये अपि पुनः भेदत्रयम् अस्ति. यथा कृदन्त, पश्यतु, त्वान्त अव्ययम्, एवं तुमुन्नन्त अव्ययम्, एवं ल्यबन्ताव्ययम्. पश्यन्तु प्रियछात्राः, सरलमस्ति. प्रियछात्राः, नोट कुर्वन्तु, सर्वं टिप्पणीं कुर्वन्तु. ಕ್ಲಾಸ್ ರೆಗ್ಯುಲರ್ ಆಗಿ ಸ್ಟಾರ್ಟ್ ಆದಾಗ ಸಂಸ್ಕೃತ ಗುರುಗಳಿಗೆ ಈ ನೋಟ್ಸನ್ನು ತೋರಿಸ್ಬೇಕು. ನಿಮ್ಮ ಶಾಲೆಯ ಮುಖ್ಯೋಪಾಧ್ಯಾಯರಿಗೆ ತೋರಿಸ್ಬೇಕು. ಮಕ್ಕಳೇ ಬಹಳ ಆನಂದ ಪಡ್ತಾರೆ. ಈ ರೀತಿಯ ಪರಿಸ್ಥಿತಿಯಲ್ಲಿಯೂ ಕೂಡ ಮಕ್ಕಳು ಎಷ್ಟು ಚೆನ್ನಾಗಿ ಸಂಸ್ಕೃತವನ್ನು ಅಧ್ಯಯನ ಮಾಡಿದಾರಲ್ಲ ಅಂಥೇಳಿ ನಿಮ್ಮನ್ನು ಪ್ರಶಂಸೆ ಮಾಡ್ತಾರೆ. ಯದಾ ಪ್ರಶಂಸಾ ಕ್ರಿಯತೆ ಉತ್ಸಾಹ ವರ್ಧತೆ. ಪಶ್ಯಂತು, ತ್ವಾಂತ ಅವ್ಯಯಂ, ತುಮುನ್ನಂತ ಅವ್ಯಯಂ, ಲ್ಯಬಂತ ಅವ್ಯಯಂ. ಇದಾನಿಂ ಏಕೈಕಂ ಪಶ್ಯಾಮಃ. ಕಥಂ ಅಸ್ಯ ಅಭಿಜ್ಞಾನಂ ಕಥಂ, ಇದನ್ನು ಗುರುತಿಸುವಿಕೆ ಹೇಗೆ ಅಂತಕ್ಕಂಥ ಪ್ರಶ್ನೆ ಬರುತ್ತೆ ಅಲ್ವಾ ಮಕ್ಕಳೇ.
त्वा प्रत्ययस्य यदि श्रवणं भवति त्वान्ताव्ययम्, तुमुन् प्रत्ययस्य श्रवणं यदि भवति तुमुन्नन्ताव्ययम्, ल्यप् इति प्रत्ययस्य श्रवणं यदि भवति ल्यबन्ताव्ययम् इति विवेकः। ಈ ರೀತಿಯಾಗಿ ತಿಳ್ಕೊಳ್ಬೇಕಾಗತ್ತೆ। ಶಬ್ದಸ್ಯ ಅಂತೆ ಏತೆ ಪ್ರತ್ಯಯಾः ಭವಂತಿ। ಜ್ಞಾತಂ ಖಲು? ಅಗ್ರೆ ಗಚ್ಚಾಮಃ। ಕ್ರಮಶಃ नियमानुसारम् उदाहरणं पश्यामः। प्रियछात्राः पश्यतु, प्रथमं किं स्वीक्रियते? त्वान्ताव्ययम्। अत्र कथं ज्ञातव्यं? परिचयः कथं प्राप्तव्यः? त्वा प्रत्ययः। पश्यन्तु, नियमं पश्यामः। द्वयोः क्रिययोः समानकर्तृकत्वे पूर्वतनक्रियावाचकधातोः त्वा प्रत्ययः भवति। नाम कश्चित् कर्ता अस्ति, क्रियाद्वयं करोति, पूर्वतनक्रियावाचकधातोः त्वा प्रत्ययः भवति। उदाहरणं पश्यामः, स्पष्टं भवति। पठन्ती अस्ति, किं करोति? अत्र बालिका पुस्तकं पठति, विद्यालयं गच्छति। एका एव कार्यद्वयं करोति, सत्यं खलु? तर्हि बालिका पुस्तकं पठति, शालां गच्छति। अत्र त्वा प्रत्ययस्य संयोजनेन पश्यतु, पठित्वा इति भवति। बालिका पुस्तकं पठित्वा शालां गच्छति। अर्थः ज्ञातः? समीचीनम्। अग्रे गच्छामः। पश्यतु, शिशुः अस्ति, आनन्देन क्रीडति। क्रीडनकानि सन्ति, आनन्देन क्रीडित्वा सन्तोषम् अनुभवति। शिशुः किं करोति? क्रीडति, सन्तोषम् अनुभवति। कथं वाक्यं? शिशुः क्रीडनकैः सह क्रीडित्वा सन्तोषम् अनुभवति। समीचीनमस्ति? ज्ञातवन्तः? क्रीडति, अनुभवति, क्रीडित्वा अनुभवति। लिखति, वदति, लिखित्वा वदति। करोति, पश्यति, कृत्वा पश्यति। पश्यतु, चित्रम् अतीव रमणीयं सुन्दरमस्ति खलु? भ्रमरः आगच्छति, मकरन्दं स्वीकरोति। तर्हि अत्र कथं वाक्यप्रयोगः? पश्यन्तु, भ्रमरः पुष्पेभ्यः मकरन्दं चूषित्वा गच्छति। भ्रमरः किं करोति? पुष्पेभ्यः मकरन्दं चूषित्वा गच्छति। अत्र त्वान्तव्ययं चूषित्वा। पश्यन्तु, अन्यविधप्रकारं पश्यामः। तुमुन्नन्ताव्ययम्। तुमुन् प्रत्ययः यत्र भवति तत्र तुमुन्नन्ताव्ययम् इति वदामः। नियमः एवम् अस्ति। पश्यन्तु, उद्देशक्रियावाचकधातोः तुमुन् प्रत्ययः भवति। गच्छति, पठति, पठितुं गच्छति। एवम् उदाहरणं भवति। प्रियछात्राः पुनः परिशीलयन्तु। उद्देशक्रियावाचकधातुः क्रियाद्वयं करोति, किमपि कर्तुं गच्छति, पठितुं गच्छति, वक्तुम् इच्छति। एतेषु स्थानेषु तुमुन् प्रत्ययः भवति। उदाहरणं पश्यामः। पश्यतु, गणेशः विद्यालयं गच्छति। अत्र प्रयोगः कथं? बालकः पठितुं विद्यालयं गच्छति। बालकः किमर्थं गच्छति विद्यालयं? पठितुं गच्छति। पठनरूपक्रियायाः उद्देश्यत्वम्, अतः तुमुन् प्रत्ययः आगतः। पठितुम् इति तुमुन्नन्त अव्ययं। ज्ञातं? बालकः पठितुं विद्यालयं गच्छति। समीचीनम्। एवं पश्यतु, पूजा क्षीरम् इच्छति। नाम पूजायाः हस्ते क्षीरम् अस्ति। तर्हि वाक्यप्रयोगः कथं? पश्यामः। पूजा क्षीरं पातुम् इच्छति। प्रियांका संस्कृतं पठितुम् इच्छति। अर्थः अवगतः? बालिका क्रीडितुम् इच्छति। अध्यापकः संस्कृतसुभाषितं वक्तुम् इच्छति। सुलभमस्ति खलु? एवं उद्देशक्रियावाचकधातोः तुमुन् प्रत्ययः भवति। अर्थः अवगतः? प्रियछात्राः पश्यन्तु, अत्र मित्राणि सन्ति, छात्राः सन्ति। सर्वे किं कुर्वन्ति? पश्यामः। बालाः मित्रैः सह क्रीडितुम् इच्छन्ति। बालाः किं कर्तुम् इच्छन्ति? मित्रैः सह क्रीडितुम् इच्छन्ति। क्रीडितुं
अत्र तुमुन्नन्त अव्ययम् अर्थः अवगतः समीचीनम् अग्रे गच्छामः पश्यन्तु दर्शन् पश्यन् अस्ति खलु पिता आपणं गच्छति फलानि आनयति एवम् इदानीं वाक्यनिर्माणं कथमस्ति अत्र एतेषाम् अव्ययानां प्रयोगः कथम् इति अवलोकयामः पिता आपणं गच्छति फलानि आनयति पश्यतु पिता आपणं गत्वा फलानि आनयति पूर्वं वाक्यद्वयम् आसीत् यदा त्वाप्रत्ययस्य प्रयोगः कृतः संयोगः कृतः तदा एकेन वाक्येनैव वयम् अभिप्रायस्य प्रकटनं कर्तुं शक्नुमः पिता आपणं गत्वा फलानि आनयति गत्वा इति त्वान्त अव्ययम् अर्थः ज्ञातः पश्यतु पिता फलानि आनेतुम् आपणं गच्छति पूर्वं त्वाप्रत्ययस्य प्रयोगः द्वितीयं पिता फलानि आनेतुम् आपणं गच्छति ತಂದೆಯವರು ಹಣ್ಣನ್ನು ತರಲು ಅಂಗಡಿಗೆ ಹೋಗ್ತಾ ಇದ್ದಾರೆ ಗಣೇಶೋತ್ಸವः ಆಗತಃ ಅತಃ ಪಿತಾ किं करोति विविधानि फलानि पूजार्थम् आनयति आनेतुं पठितुं गन्तुं एवं प्रयोगः करणीयः अर्थः अवगतः अग्रे गच्छामः पश्यन्तु पुनः अन्यविधप्रयोगं पश्यामः छात्राः ग्रन्थालयं गच्छन्ति तत्र पुस्तकानि पठन्ति पश्यन्तु छात्राः ग्रन्थालयं गच्छन्ति पुस्तकानि पठन्ति एकं वाक्यं रचयामः छात्राः ग्रन्थालयं गत्वा पुस्तकानि पठन्ति पश्यतु गमनरूपक्रियायाः त्वाप्रत्ययः आगतः ग्रन्थालयं गत्वा पुस्तकानि पठन्ति एकमेव वाक्यं सिद्धम् अभवत् एवं वाक्यद्वयस्यापि एकं वाक्यं कर्तुम् अस्य अव्ययस्य उपयोगः अस्ति अर्थः अवगतः समीचीनम् छात्राः पुस्तकानि पठितुं ग्रन्थालयं गच्छन्ति उद्देशः कः पठनरूपक्रिया अतः पुस्तकानि पठितुं ग्रन्थालयं गच्छन्ति पठितुम् इति तुमुन्नन्त अव्ययम् अर्थः ज्ञातः समीचीनम् इदानीं ल्यबन्ताव्ययम् ल्यप्रत्ययः नियमः एवं वर्तते यदा धातोः पूर्वम् उपसर्गः भवति तदा त्वाप्रत्ययस्य स्थाने ल्यप् आदेशः भवति पश्यतु त्वाप्रत्ययः पूर्वं विधीयते यदि धातोः पूर्वम् उपसर्गः भवति तदा तस्यैव त्वाप्रत्ययस्य स्थाने ल्यप् इति आदेशः भवति उपसर्गः अंद्रेनु आचार्य उपसर्गस्य कः अर्थः इति प्रश्नः भवति उपसर्गाः 22 सन्ति धातोः अर्थमेव परिवर्तयति यथा प्रविशति उपविशति इत्यत्र वयं पश्यामः छात्रः प्रविशति प्रवेशमार्ताने ಅಂತ ಅರ್ಥ दर्शनः उपविशति ಕೂತ್ಕೊಳ್ತಾನೆ ಅಂತ ಅರ್ಥ ವಿಶತಿ इति एकमेव क्रियापदं उपसर्गस्य संयोगेन अर्थव्यत्यासं प्राप्नोति उदाहरणं पश्यामः स्पष्टं भवति पश्यतु अत्र अविनाशः उपविश्य वदति उपविश्य पठति पश्यतु अविनाशः किं करोति उत्थाय उत्तरं वदति उपविश्य पठति अत्र ल्यप् प्रत्ययः अस्ति ल्यबन्त अव्ययम् अविनाशः कक्ष्यायाम् उपविश्य पठति पश्यतु अविनाशः कक्ष्यायाम् उपविश्य पठति किं करोति उपविश्य पश्यतु कथमस्ति बहु सुन्दरः अविनाशः सम्यक् करोति अत्र वयं ल्यबन्ताव्ययम् इति वदामः एषा बालिका विलिख्य उत्तरं पठति पूर्वम् उत्तरं लिखति अनन्तरं पठति तर्हि कथं प्रयोगः पश्यन्तु लता उत्तरं विलिख्य पठति कीर्तना गणेशं प्रणम्य प्रार्थनां करोति पूजा उपविश्य संस्कृतं पठति एवं अत्र विलिख्य इति ल्यबन्त अव्ययम् एका एव बालिका क्रियाद्वयं करोति
विलिखति पठति अर्थात् ज्ञातः अत्र वयं लेबन्ताव्ययम् इति वदामः पूर्वम् उपसर्गः अस्ति यत्र उपसर्गः भवति अनुक्षणं त्वा प्रत्ययस्य स्थाने लेप् इति आदेशः भवति प्रणम्य विचिन्त्य विलिख्य एवम् उदाहरणानि द्रष्टव्यानि पश्यन्तु भूमिः परिभ्रमति भूमिः कथम् अस्ति अत्र परिभ्रमति तर्हि एवं प्रयोगः करणीयः भूमिः सूर्यं परिभ्रम्य दिवारात्रिः च भवतः कथं दिवा अथवा रात्रिः संभवति इति चेत् भूमिः सूर्यं परिभ्रम्य अत्र परिभ्रम्य इति अन्यवर्णेन लिखितमस्ति प्रियछात्राः परि इति उपसर्गः अस्ति लेप् इति आदेशः आगतः परिभ्रम्य इति लेबन्त अव्ययं सरलमस्ति खलु अव्ययस्य परिचयः अतीव सुलभः खलु प्रियछात्राः परिभ्रम्य इति लेबन्त अव्ययं समीचीनं पश्यतु क्रियाकलापः अधिगतस्य विषयस्य दृढीकरणार्थं क्रियाकलापः दीयते ध्यानेन पश्यत पठत मಕ್ಕಳೇ ನಿಧಾನವಾಗಿ ನೋಡಿ ನಿಮಗೆ ಆ ದೃಶ್ಯದ ಸಮಗ್ರ ಪರಿಚಯ ಆಗುತ್ತೆ ಅಲ್ಲಿ ಏನೇನೆಲ್ಲ ಕ್ರಿಯೆಗಳು ನಡೀತಾ ಇದ್ದಾವೆ ಅನ್ನೋದನ್ನು ಗಮನಿಸಿ ಅದನ್ನು ನೋಡಿಕೊಂಡು ನೀವೇ ಒಂದು ಅನುಚ್ಛೇದವನ್ನು ಬರೀಬೇಕು ಇವಾಗ ಸಮೀಚೀನಂ ಪಶ್ಯಂತು ಸುಂದರಂ ಉದ್ಯಾನಮಸ್ತಿ ಉಷಃ ಕಾಲಃ ಪ್ರಾತಃ ಕಾಲಃ अस्ति ಕೇಚನ ಕ್ರೀಡಂತಿ ಕೇಚನ ಗಚ್ಚಂತಿ ಕೇಚನ ಧಾವಂತಿ ಸಮೀಚೀನಂ सम्यक् परिशीलयतु किं किं वाक्यं कर्तुं शक्नुवन्ति प्रियांका प्रयत्नं करोतु कीर्तना प्रयत्नं करोतु किं कर्तुं शक्यते अत्र एतेषाम् अव्ययानाम् उपयोगः करणीयः ಈವಾಗಲೇ ಹೇಳಿಕೊಟ್ಟಿರುವ ಎಲ್ಲ ಅವ್ಯಯಗಳನ್ನು ಉಪಯೋಗಿಸಿ ವಾಕ್ಯವನ್ನು ಮಾಡಿ ನೀವು ಈ ರೀತಿ ಮಾಡಿದಿರಾ ಅಂತ ಭಾವಿಸ್ತಾ ಇದಾनीಂ ಅನುಚ್ಛೇದಂ ಪಶ್ಯಾಮಃ ಪ್ರಿಯ ಛಾತ್ರಾಃ ಏತತ್ ಉದ್ಯಾನಂ अत्र जनाः आगत्य प्रतिदिनं विहरन्ति बहु समीचीनम् अत्र बालाः क्रीडित्वा आनन्दम् अनुभवन्ति अतीव उत्तमं महिलाः विहारं कर्तुम् आगच्छन्ति सरलमस्ति जनाः वायुविहारेण उत्तमम् आरोग्यं प्राप्य सुखिनः भवन्ति पश्यतु अन्यवर्णेन पदानि सन्ति आगत्य क्रीडित्वा कर्तुं प्राप्य कुत्रचित् त्वान्ताव्ययं कुत्रचित् तुमुन्नन्ताव्ययम् आगत्य इत्यत्र आ इति उपसर्गः क्रीडित्वा इत्यत्र त्वा प्रत्ययः कर्तुम् इत्यत्र तुमुन् प्रत्ययः प्राप्य इत्यत्र लेप् प्रत्ययः मಕ್ಕಳೇ ಹೀಗೆ ನೀವು ಅವ್ಯಯವನ್ನು ಪರಿಚಯಿಸಿಕೊಂಡು ವಾಕ್ಯವನ್ನು ರಚನೆ ಮಾಡುವ ಕೌಶಲವನ್ನು ವೃದ್ಧಿಸಿಕೊಂಡದ್ದೇ ಆದಲ್ಲಿ ಅನುವಾದವನ್ನು ನೀವು ಬಹಳ ಸರಳವಾಗಿ ಬರೀತೀರಾ सर्वत्रापि वाक्यरचनां कुर्वन्ति प्रयोगं कर्तुं समर्थाः भवन्ति अतः अव्ययस्य ज्ञानम् अतीव अनिवार्यम् अस्मिन् वर्षे कृदन्त अव्ययानां प्रयोगः कर्तुं समर्थाः भवेयुः समीचीनं सामर्थ्यं सम्पादयन्ति पुनः पुनः अभ्यासं कुर्वन्ति खलु हां ನಾವು ವಿಶ್ವಾಸ ಇಡಬಹುದಾ ಅವಶ್ಯವಾಗಿ पश्यतु शिशुः निद्राति हस्ते किम् अस्ति क्षीरमस्ति पश्यतु शिशुः क्षीरं पीत्वा निद्राति शिशुः क्षीरं पीत्वा निद्राति एकैव कर्ता कार्यद्वयं निद्राकरणम् अपि च पानं क्षीरस्य पानम् अतः शिशुः क्षीरं पीत्वा निद्राति पीत्वा इति त्वान्त अव्ययं जलं पीत्वा गच्छति एवम् अन्यान्य वाक्यानि कर्तुं वयं प्रयत्नं कुर्मः जलं पीत्वा शालां गच्छति आम्ररसं पीत्वा वैद्यालयं गच्छति एवं भिन्नभिन्नसन्दर्भेषु वाक्यानि करणीयानि सन्दर्भानुगुणं वाक्यरचना कौशलसम्पादनं समीचीनं ಬೇರೆ ಬೇರೆ ಸಂದರ್ಭ ನೋಡಿ ವಾಕ್ಯವನ್ನು ಮಾಡುವ ಸಾಮರ್ಥ್ಯವನ್ನು ಬೆಳೆಸ್ಕೊಳ್ಳಿ ಪಶ್ಯತು ನೃತ್ಯಂ ಕರೋತಿ यदा नृत्यं पश्यामः सर्वे आनन्दम् अनुभवन्ति किमर्थं तत्र नवरसाः भवन्ति पश्यतु एषा किं करोति महिला नृत्यं कृत्वा जनान् तोषयति नृत्यं करोति सन्तोषं जनयति बहु सम्यक् अस्ति खलु पुनः पश्यतु महिला नृत्यं कृत्वा जनान्
तोषयति नाम नृत्यकरणेन जनाः आनन्दम् अनुभवन्ति कृत्वा इति त्वान्त अव्ययम् अत्र एकः पुरुषः किं करोति पश्यतु सूर्यनमस्कारं करोति सूर्यनमस्कारं कृत्वा उत्तमम् आरोग्यं सम्पादयति शरीरमाद्यं खलु धर्मसाधनं सूर्यनमस्कारं करोति आरोग्यं सम्पादयति सूर्यनमस्कारं कृत्वा आरोग्यं सम्पादयति कृत्वा इति त्वान्त अव्ययम् एक एव कर्ता कार्यद्वयं करोति सूर्यस्य नमस्कारः अपि च आरोग्यस्य प्राप्तिः अतः कृत्वा इति त्वान्त अव्ययम् पश्यतु अत्र विकासः स्नानं करोति विकासः किं करोति स्नानं करोति उपाहारमपि स्वीकरोति कथं वाक्यं विकासः स्नानं कृत्वा उपाहारं स्वीकरोति पुनः पश्यतु दर्शनः स्नानं कृत्वा उपाहारं स्वीकरोति एवं अविनाशः स्नानं कृत्वा उपाहारं स्वीकरोति कृत्वा इति अव्ययम् पश्यतु एषः तर्तुम् इच्छति एषः किम् इच्छति तर्तुं तरणतालं गच्छति एषः कुत्र गच्छति तरणतालं गच्छति किं कर्तुं गच्छति तर्तुं तरति नाम स्विम्मिङ्ग् तरति विनयः तर्तुं तरणतालं गच्छति अतीव समीचीनं खलु वयम् आतपकाले उष्णकाले इच्छामः एवं स्नानं कर्तुं समीचीनं छात्राः पश्यतु शाला वार्षिकोत्सवः गणेशोत्सवः आगतः गणेशोत्सव सन्दर्भे छात्राः गातुम् इच्छन्ति पश्यतु इदानीं कथं वाक्यरचना करणीया बालाः गणेन सह गातुम् इच्छन्ति ग्रूप् साङ्ग् इति वदामः खलु प्रियछात्राः बालाः गणेन सह गातुम् इच्छन्ति गातुम् इति तुमुनन्त अव्ययम् पठितुं वक्तुं श्रोतुम् अत्र सर्वत्रापि तुमुनन्त अव्ययम् अग्रे गच्छामः भयं भवति कः प्राणी एषः व्याघ्रः आगतः पश्यतु व्याघ्रः आगतः वेगेन आगच्छति इदानीम् ऊहां कुर्वन्ति भवन्तः नीवे ಗೆಸ್ ಮಾಡ್ತಾ ಇದ್ದೀರಾ ಏನಿರಬಹುದು ಅಂತ ಪಶ್ಯತು ಮೃಗಯಾರ್ಥಂ ಆಗತಃ ಬೇಟೆಯಾಡಲಿಕ್ಕೆ ಬಂದಿದೆ ತತ್ರ ಹರಿಣಃ ಅಸ್ತಿ ಪಶ್ಯತು ವೇಗೇನ ಆಗಚ್ಚತಿ ಹರಿಣಃ ದೃಷ್ಟ್ವಾ ವ್ಯಾಘ್ರಂ ದೃಷ್ಟ್ವಾ ಧಾವತಿ ಅಥವಾ ವ್ಯಾಘ್ರಃ ಹರಿಣಂ ಖಾದಿತುಂ ಆಗತಃ ಭಿನ್ನವಾಕ್ಯಂ ಕರ್ತುಂ ಶಕ್ನುಮಃ ಸಂದರ್ಭ ನೋಡಿ ವಾಕ್ಯ ಮಾಡುವ ಕೌಶಲವನ್ನು ಸಂಪಾದಿಸಿಕೊಳ್ಳಬೇಕು ಆವಾಗಲೇ ಸಂಸ್ಕೃತ ಭಾಷೆಯಲ್ಲಿ ನೀವು ಸರಳವಾಗಿ ಮಾತನಾಡಬಹುದು ಅಷ್ಟೇ ಅಲ್ಲ ಸಂಸ್ಕೃತ ಗುರುಗಳು ಮಾಡಿದ ಪಾಠವನ್ನು ಚೆನ್ನಾಗಿ ಅರ್ಥೈಸಿಕೊಳ್ಳಬಹುದು ಅತ್ರ ಪಶ್ಯತು ವ್ಯಾಘ್ರಃ ಹರಿಣಂ ಖಾದಿತುಂ ಧಾವತಿ ಖಾದಿತುಂ ತುಮ್ನಂತ ಅವ್ಯಯಂ ಹರಿಣಃ ವ್ಯಾಘ್ರಂ ದೃಷ್ಟ್ವಾ ಧಾವತಿ ದೃಷ್ಟ್ವಾ ತ್ವಾಂತ ಅವ್ಯಯಂ एवं संदर्भानुगुणं वाक्यरचना करणीया सरलमस्ति खलु प्रिय छात्राः पश्यतु कक्षा अस्ति गुरुः प्रश्नं पृच्छति अविनाशः आगतः अविनाशः उत्थाय उत्तरं वदति उत्थाय लेबन्त अव्ययम् उपविश्य पाठं पठति उपविश्य लेबन्त अव्ययम् पश्यतु उत्थाय उपविश्य उत्थाय इत्यत्र उत्तिति उपसर्गः उपविश्य इत्यत्र उप इति उपसर्गः गणेशः उत्थाय उत्तरं वदति दर्शनः उत्थाय उत्तरं वदति प्रियांका उत्थाय उत्तरं वदति भिन्न भिन्न वाक्यानि करणीयानि पश्यतु मातृदेवो भव पितृदेवो भव आचार्यदेवो भव इति वदामः अत्र बालिका किं करोति माता पितरौ प्रणमति शालां गच्छति वाक्यस्य रचना कथं भवति पश्यतु वनिता पितरौ प्रणम्य शालां गच्छति वनिता पितरौ प्रणम्य शालां गच्छति वनिता ಎಂಬ ಬಾಲಕಿ ತಂದೆ ತಾಯಿಯರನ್ನು ನಮಸ್ಕರಿಸಿ ಶ್ರದ್ಧೆಯಿಂದ ಶಾಲೆಗೆ ಹೋಗ್ತಾ ಇದ್ದಾಳೆ ಅರ್ಥ ಜ್ಞಾತಃ वनिता पितरौ प्रणम्य शालां गच्छति अग्रे गच्छामः प्रिय छात्राः पश्यतु वानरः अत्र विराजते किं करोति पश्यामः सावधानेन पश्यन्तु
ಫಲಂ ಆನೀಯ ಮಿತ್ರಾಯ ದದಾತಿ. ಪಶ್ಯತು, ಪ್ರಾಣಿಯಲ್ಲಿ ಎಷ್ಟು ಪ್ರಾಣಿ ದಯೆ ಇರುತ್ತೆ ನೋಡಿ, ಸ್ನೇಹಕ್ಕೆ ಎಷ್ಟು ಮೌಲ್ಯ ಇರುತ್ತೆ ನೋಡಿ, ಬೆಲೆ ಕಟ್ಟಲಿಕ್ಕಾಗಲ್ಲ. ಪುನಃ ಪಶ್ಯತು, ವಾನರಃ ಫಲಂ ಆನೀಯ ಕಿಂ ಕರೋತಿ ಮಿತ್ರಾಯ ದದಾತಿ. ಮಿತ್ರಾಯ ದದಾತಿ ಸमीचीनम्. आनीय इत्यत्र ल्यप्रत्ययः अस्ति, ल्यबन्त अव्ययम्. प्रियछात्राः अग्रे गच्छामः. समीचीनम्. अत्र विकल्पप्रश्नाः दीयन्ते, उत्तरं पश्यामः. ದ್ವಿವಾರಂ ಪಠಾಮಿ, 2 ಸರಿ ಓದ್ತೀನಿ, ಆವಾಗ ನೀವು ಉತ್ತರ ಬರಿತಾ ಹೋಗಬೇಕು ನಿಮ್ಮ ನೋಟ್ಬುಕ್ಕಲ್ಲಿ. ಆಮೇಲೆ ಉತ್ತರವನ್ನು ನೋಡೋಣ, ಸರಿ ಇದೆಯಾ ಇಲ್ವಾ ಅಂತ ಪರಿಶೀಲನೆ ಮಾಡ್ಕೊಳ್ಳಿ. ಸ್ವಯಂ ಮೌಲ್ಯಮಾಪನ. ಸಮುಚಿತಂ ಉತ್ತರಂ ಚಿತ್ವಾ ಕ್ರಮಾಕ್ಷರೇಣ ಸಹ ರಿಕ್ತಸ್ಥಾನೆ ಲಿಖತ. ಪಶ್ಯತು, ತ್ವಾ ಕ್ತ ತುಮುನ್ ಲ್ಯಪ್ ಏತೇಷು ಸಮೂಹೇತರ ಪದಂ ಇದಂ ಭವತಿ ಇತಿ ಅಸ್ತಿ. ಪಶ್ಯತು, ತ್ವಾ ಕ್ತ ತುಮುನ್ ಲ್ಯಪ್. ಎಷ್ಟು ಸರಳವಾಗಿದೆ. ಯಾವುದು ಸಮೂಹೇತರ ಪದ ಇರ್ಬೋದು ಇದರಲ್ಲಿ? ಹಾಂ, ಪಶ್ಯತು, ತುಮುನ್ ತ ಲ್ಯಪ್ ತ್ವಾ ಇತಿ ಅಸ್ತಿ. ಅತ್ರ ಏಕಂ ಪದಂ ಸಮೂಹೇತರಂ ಅಸ್ತಿ, ಅದು ಆ ಗುಂಪಿಗೆ ಸೇರಲ್ಲ. ಯಾವುದು ಅಂತ ಗೆಸ್ ಮಾಡ್ತೀರಾ ಮಕ್ಕಳೇ? ಹಾಂ, ಬರೆದ್ರಿ ಅಲ್ವಾ? ನೋಡೋಣವಾ? ಬಹು ಸಮೀಚೀನಂ. ಅತ್ರ ತ ಇತಿ ಪ್ರತ್ಯಯಃ. ಅನ್ಯೇ ಸರ್ವೇ ಪ್ರತ್ಯಯ ಕಥಂ ಸಂತಿ? ತುಮುನ್ ಲ್ಯಪ್ ತ್ವಾ ಅವ್ಯಯ ವಿಶಿಷ್ಟ ಪ್ರತ್ಯಯಾಃ. ತ ಇತಿ ಭೂತ ಕೃದಂತಂ ಬೋಧಯಿತುಂ ಏಷಃ ಪ್ರತ್ಯಯಃ ಪ್ರಯುಜ್ಯತೆ. ಅಗ್ರೆ ಗಚ್ಚಾಮಃ. ಪಶ್ಯತು, ಕ್ರೀಡ್ ಕ್ರೀಡಿತ್ವಾ ಇತಿ ಭವತಿ. ಗಮ್ ಕಿಂ ಭವತಿ? ಗತ್ವಾ ಗಂತುಂ ಆಗತ್ಯ ಗತಃ. ವಿಕಲ್ಪಾಃ ದತ್ತಾಃ. ಏಕಂ ಅತ್ರ ಸಾಧು ಉತ್ತರಂ ಅಸ್ತಿ, ತತ್ ಲೇಖನೀಯಂ. हो लिखितवन्तः. पश्यतु, गत्वा इति अस्ति, बहु समीचीनं. गत्वा इत्युक्त्वा अन्त अव्ययं वनाय पाठाय सीतायै अनुभूय. एतेषु समूहेतरपदं किम् अस्ति पश्यामः. सीतायै पाठाय अनुभूय वनाय. अनुभूय बहु समीचीनं. ल्यबन्ताव्ययम्. अनुभूय इत्यत्र ल्यप्रत्ययः अस्ति. उत्तरम् अतीव समीचीनम्. अग्रे गच्छामः. प्रिय छात्राः पश्यन्तु, एतावत्पर्यन्तम् अधिगतपाठ्यांशाः एवं सन्ति. पश्यामः. कृदन्तः, कृदन्तभेदाः, कृदन्त अव्ययानि तत्र भेदाः, एवं त्वा प्रत्ययः, तुमुन् प्रत्ययः, ल्यप् प्रत्ययः, तत्र उदाहरणानि. एवं एते अंशाः अस्माभिः अवगताः. इदानीं गृहकार्यं पश्यामः. उत्तराणि लिखत. कृदन्तः नाम किं? तुमुन् प्रत्ययः कदा प्रयुज्यते? त्वा प्रत्ययः कदा प्रयुज्यते? एवं द्वितीय प्रधानप्रश्नः. कृदन्त अव्ययानि चित्वा प्रत्ययस्य नाम लिखत. कर्मकराः कार्यं कृत्वा गच्छन्ति. अध्यापकः पाठं बोधयितुं गच्छति. एवं बालकः उत्तरं विलिख्य पठति. समीचीनं. प्रिय छात्राः, पुनः पुनः एवं व्याकरण अंशान् सम्यक् पठामः, अवगच्छामः. प्रिय छात्राः, एवं सर्वान् विषयान् पुनः पुनः अवगच्छन्तु, सम्यक् संस्कृतं पठन्तु. वदतु संस्कृतं, जयतु भारतं. धन्यवादः.